श्रीनारायणस्तोत्रम्। नारायणाय नलिनायतलोचनाय नाथाय पत्ररथनायकवाहनाय नालीकसद्मरमणीयभुजान्तराय नव्याम्बुदाभरुचिराय नमः परस्मै। ॐ नमो वासुदेवाय लोकानुग्रहकारिणे धर्मस्य स्थापनार्थाय यथेच्छवपुषे नमः। सृष्टिस्थित्यनुसंहारान् मनसा कुर्वते नमः। संहृत्य सकलान् लोकान् शायिने वटपल्लवे सदानन्दाय शान्ताय चित्स्वरूपाय विष्णवे स्वेच्छाधीनचरित्राय निरीशायेश्वराय च मुक्तिप्रदायिने सद्यो मुमुक्षूणां महात्मनां वसते भक्तचित्तेषु हृदये योगिनामपि। चराचरमिदं कृत्स्नं तेजसा व्याप्य तिष्ठते विश्वाधिकाय महतो महतेडोरणीयसे। स्तूयमानाय दान्ताय वाक्यैरुपनिषद्भवैः अपारघोरसंसार सागरोत्तारहेतवे नमस्ते लोकनाथाय लोकातीताय ते नमः। नमः परमकल्याण निधये परमात्मने अच्युताय प्रमेयाय निर्गुणाय नमो नमः। नमः सहस्रशिरसे नमः सततभास्वते नमः कमलनेत्राय नमोऽनन्ताय विष्णवे। नमस्त्रिमूर्तये धात्रे नमस्त्रियुगशक्तये नमः समस्तसुहृदे नमः सततजिष्णवे। शङ्खचक्रगदापद्म धारिणे लोकधारिणे स्फुरत्किरीटकेयूर मुकुटाङ्गदधारिणे निर्द्वन्द्वाय निरीहाय निर्विकाराय वै नमः। पाहि मां पुण्डरीकाक्ष शरण्यशरणागतं त्वमेव सर्वभूतानामाश्रयः परमागतिः। त्वयि स्थितं यथा चित्तं न मे चञ्चलतां व्रजेत् तथा प्रसीद देवेश शरण्यं त्वागतोऽस्म्यहम्। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमो नमः। नारायणाय नलिनायतलोचनाय नाथाय पत्ररथनायकवाहनाय नालीकसद्मरमणीयभुजान्तराय नव्याम्बुदाभरुचिराय नमः परस्मै। ॐ नमो वासुदेवाय लोकानुग्रहकारिणे धर्मस्य स्थापनार्थाय यथेच्छवपुषे नमः। सृष्टिस्थित्यनुसंहारान् मनसा कुर्वते नमः। संहृत्य सकलान् लोकान् शायिने वटपल्लवे सदानन्दाय शान्ताय चित्स्वरूपाय विष्णवे स्वेच्छाधीनचरित्राय निरीशायेश्वराय च मुक्तिप्रदायिने सद्यो मुमुक्षूणां महात्मनां वसते भक्तचित्तेषु हृदये योगिनामपि। चराचरमिदं कृत्स्नं तेजसा व्याप्य तिष्ठते विश्वाधिकाय महतो महतेडोरणीयसे। स्तूयमानाय दान्ताय वाक्यैरुपनिषद्भवैः अपारघोरसंसार सागरोत्तारहेतवे नमस्ते लोकनाथाय लोकातीताय ते नमः। नमः परमकल्याण निधये परमात्मने अच्युताय प्रमेयाय। निर्गुणाय नमो नमः। नमः सहस्रशिरसे नमः सततभास्वते नमः कमलनेत्राय नमोऽनन्ताय विष्णवे। नमस्त्रिमूर्तये धात्रे नमस्त्रियुगशक्तये नमः समस्तसुहृदे नमः सततजिष्णवे। शङ्खचक्रगदापद्म धारिणे लोकधारिणे स्फुरत्किरीटकेयूर मुकुटाङ्गदधारिणे निर्द्वन्द्वाय निरीहाय निर्विकाराय वै नमः। पाहि मां पुण्डरीकाक्ष शरण्यशरणागतं त्वमेव सर्वभूतानामाश्रयः परमागतिः। त्वयि स्थितं यथा चित्तं न मे चञ्चलतां व्रजेत् तथा प्रसीद देवेश शरण्यं त्वागतोऽस्म्यहं। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमो नमः। नारायणाय नलिनायतलोचनाय नाथाय पत्ररथनायकवाहनाय नालीकसद्मरमणीयभुजान्तराय नव्याम्बुदाभरुचिराय नमः परस्मै। ॐ नमो वासुदेवाय लोकानुग्रहकारिणे धर्मस्य स्थापनार्थाय यथेच्छवपुषे नमः। सृष्टिस्थित्यनुसंहारान् मनसा कुर्वते नमः। संहृत्य सकलान् लोकान् शायिने वटपल्लवे सदानन्दाय शान्ताय चित्स्वरूपाय विष्णवे स्वेच्छाधीनचरित्राय निरीशायेश्वराय च मुक्तिप्रदायिने सद्यो मुमुक्षूणां महात्मनां वसते भक्तचित्तेषु हृदये योगिनामपि। चराचरमिदं कृत्स्नं तेजसा व्याप्य तिष्ठते विश्वाधिकाय महतो महतेडोरणीयसे। स्तूयमानाय दान्ताय वाक्यैरुपनिषद्भवैः अपारघोरसंसार सागरोत्तारहेतवे नमस्ते लोकनाथाय लोकातीताय ते नमः। नमः परमकल्याण निधये परमात्मने अच्युताय प्रमेयाय निर्गुणाय नमो नमः। नमः सहस्रशिरसे नमः सततभास्वते नमः कमलनेत्राय नमोऽनन्ताय विष्णवे। नमस्त्रिमूर्तये धात्रे नमस्त्रियुगशक्तये नमः समस्तसुहृदे नमः सततजिष्णवे। शङ्खचक्रगदापद्म धारिणे लोकधारिणे स्फुरत्किरीटकेयूर मुकुटाङ्गदधारिणे निर्द्वन्द्वाय निरीहाय निर्विकाराय वै नमः। पाहि मां पुण्डरीकाक्ष शरण्यशरणागतं त्वमेव सर्वभूतानामाश्रयः परमागतिः। त्वयि स्थितं यथा चित्तं न मे चञ्चलतां व्रजेत् तथा प्रसीद देवेश शरण्यं त्वागतोऽस्म्यहं। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमो नमः। नारायणाय नलिनायतलोचनाय नाथाय पत्ररथनायकवाहनाय नालीकसद्मरमणीयभुजान्तराय नव्याम्बुदाभरुचिराय नमः परस्मै। ॐ नमो वासुदेवाय लोकानुग्रहकारिणे धर्मस्य स्थापनार्थाय यथेच्छवपुषे नमः। सृष्टिस्थित्यनुसंहारान् मनसा कुर्वते नमः। संहृत्य सकलान् लोकान् शायिने वटपल्लवे सदानन्दाय शान्ताय चित्स्वरूपाय विष्णवे स्वेच्छाधीनचरित्राय निरीशायेश्वराय च मुक्तिप्रदायिने सद्यो मुमुक्षूणां महात्मनां वसते भक्तचित्तेषु हृदये योगिनामपि। चराचरमिदं कृत्स्नं तेजसा व्याप्य तिष्ठते विश्वाधिकाय महतो महतेडोरणीयसे। स्तूयमानाय दान्ताय वाक्यैरुपनिषद्भवैः अपारघोरसंसार सागरोत्तारहेतवे नमस्ते लोकनाथाय लोकातीताय ते नमः। नमः परमकल्याण निधये परमात्मने अच्युताय प्रमेयाय निर्गुणाय नमो नमः। नमः सहस्रशिरसे नमः सततभास्वते नमः कमलनेत्राय नमोऽनन्ताय विष्णवे। नमस्त्रिमूर्तये धात्रे नमस्त्रियुगशक्तये नमः समस्तसुहृदे नमः सततजिष्णवे। शङ्खचक्रगदापद्म धारिणे लोकधारिणे स्फुरत्किरीटकेयूर मुकुटाङ्गदधारिणे निर्द्वन्द्वाय निरीहाय निर्विकाराय वै नमः। पाहि मां पुण्डरीकाक्ष शरण्यशरणागतं त्वमेव सर्वभूतानामाश्रयः परमागतिः। त्वयि स्थितं यथा चित्तं न मे चञ्चलतां व्रजेत् तथा प्रसीद देवेश शरण्यं त्वागतोऽस्म्यहम्। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमो नमः। नारायणाय नलिनायतलोचनाय नाथाय पत्ररथनायकवाहनाय नालीकसद्मरमणीयभुजान्तराय नव्याम्बुदाभरुचिराय नमः परस्मै। ॐ नमो वासुदेवाय लोकानुग्रहकारिणे धर्मस्य स्थापनार्थाय यथेच्छवपुषे नमः। सृष्टिस्थित्यनुसंहारान् मनसा कुर्वते नमः। संहृत्य सकलान् लोकान् शायिने वटपल्लवे सदानन्दाय शान्ताय चित्स्वरूपाय विष्णवे स्वेच्छाधीनचरित्राय निरीशायेश्वराय च मुक्तिप्रदायिने सद्यो मुमुक्षूणां महात्मनां वसते भक्तचित्तेषु हृदये योगिनामपि। चराचरमिदं कृत्स्नं तेजसा व्याप्य तिष्ठते विश्वाधिकाय महतो महतेडोरणीयसे। स्तूयमानाय दान्ताय वाक्यैरुपनिषद्भवैः अपारघोरसंसार सागरोत्तारहेतवे नमस्ते लोकनाथाय लोकातीताय ते नमः। नमः परमकल्याण निधये परमात्मने अच्युताय प्रमेयाय निर्गुणाय नमो नमः। नमः सहस्रशिरसे नमः सततभास्वते नमः कमलनेत्राय नमोऽनन्ताय विष्णवे। नमस्त्रिमूर्तये धात्रे नमस्त्रियुगशक्तये नमः समस्तसुहृदे नमः सततजिष्णवे। शङ्खचक्रगदापद्म धारिणे लोकधारिणे स्फुरत्किरीटकेयूर मुकुटाङ्गदधारिणे। निर्द्वन्द्वाय निरीहाय निर्विकाराय वै नमः। पाहि मां पुण्डरीकाक्ष शरण्यशरणागतं त्वमेव सर्वभूतानामाश्रयः परमागतिः। त्वयि स्थितं यथा चित्तं न मे चञ्चलतां व्रजेत्। तथा प्रसीद देवेश शरण्यं त्वागतोऽस्म्यहं। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमो नमः। नारायणाय नलिनायतलोचनाय नाथाय पत्ररथनायकवाहनाय नालीकसद्मरमणीयभुजान्तराय नव्याम्बुदाभरुचिराय नमः परस्मै। ॐ नमो वासुदेवाय लोकानुग्रहकारिणे धर्मस्य स्थापनार्थाय यथेच्छवपुषे नमः। सृष्टिस्थित्यनुसंहारान् मनसा कुर्वते नमः। संहृत्य सकलान् लोकान् शायिने वटपल्लवे सदानन्दाय शान्ताय चित्स्वरूपाय विष्णवे स्वेच्छाधीनचरित्राय निरीशायेश्वराय च मुक्तिप्रदायिने सद्यो मुमुक्षूणां महात्मनां वसते भक्तचित्तेषु हृदये योगिनामपि। चराचरमिदं कृत्स्नं तेजसा व्याप्य तिष्ठते विश्वाधिकाय महतो महतेडोरणीयसे। स्तूयमानाय दान्ताय वाक्यैरुपनिषद्भवैः अपारघोरसंसार सागरोत्तारहेतवे नमस्ते लोकनाथाय लोकातीताय ते नमः। नमः परमकल्याण निधये परमात्मने अच्युताय प्रमेयाय निर्गुणाय नमो नमः। नमः सहस्रशिरसे नमः सततभास्वते नमः कमलनेत्राय नमोऽनन्ताय विष्णवे। नमस्त्रिमूर्तये धात्रे नमस्त्रियुगशक्तये नमः समस्तसुहृदे नमः सततजिष्णवे। शङ्खचक्रगदापद्म धारिणे लोकधारिणे स्फुरत्किरीटकेयूर मुकुटाङ्गदधारिणे निर्द्वन्द्वाय निरीहाय निर्विकाराय वै नमः। पाहि मां पुण्डरीकाक्ष शरण्यशरणागतं त्वमेव सर्वभूतानामाश्रयः परमागतिः। त्वयि स्थितं यथा चित्तं न मे चञ्चलतां व्रजेत्। तथा प्रसीद देवेश शरण्यं त्वागतोऽस्म्यहं। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमो नमः। नारायणाय नलिनायतलोचनाय नाथाय पत्ररथनायकवाहनाय नालीकसद्मरमणीयभुजान्तराय नव्याम्बुदाभरुचिराय नमः परस्मै। ॐ नमो वासुदेवाय लोकानुग्रहकारिणे धर्मस्य स्थापनार्थाय यथेच्छवपुषे नमः। सृष्टिस्थित्यनुसंहारान् मनसा कुर्वते नमः। संहृत्य सकलान् लोकान् शायिने वटपल्लवे सदानन्दाय शान्ताय चित्स्वरूपाय विष्णवे स्वेच्छाधीनचरित्राय निरीशायेश्वराय च मुक्तिप्रदायिने सद्यो मुमुक्षूणां महात्मनां वसते भक्तचित्तेषु हृदये योगिनामपि। चराचरमिदं कृत्स्नं। तेजसा व्याप्य तिष्ठते। विश्वाधिकाय महतो महतेडोरणीयसे स्तूयमानाय दान्ताय वाक्यैरुपनिषद्भवैः अपारघोरसंसार सागरोत्तारहेतवे नमस्ते लोकनाथाय लोकातीताय ते नमः। नमः परमकल्याण निधये परमात्मने अच्युताय प्रमेयाय निर्गुणाय नमो नमः। नमः सहस्रशिरसे नमः सततभास्वते नमः कमलनेत्राय नमोऽनन्ताय विष्णवे नमस्त्रिमूर्तये धात्रे नमस्त्रियुगशक्तये नमः समस्तसुहृदे नमः सततजिष्णवे शङ्खचक्रगदापद्म धारिणे लोकधारिणे स्फुरत्किरीटकेयूर मुकुटाङ्गदधारिणे निर्द्वन्द्वाय निरीहाय निर्विकाराय वै नमः। पाहि मां पुण्डरीकाक्ष शरण्यशरणागतं त्वमेव सर्वभूतानामाश्रयः परमागतिः। त्वयि स्थितं यथा चित्तं न मे चञ्चलतां व्रजेत्। तथा प्रसीद देवेश शरण्यं त्वागतोऽस्म्यहं। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमो नमः। नारायणाय नलिनायतलोचनाय नाथाय पत्ररथनायकवाहनाय नालीकसद्मरमणीयभुजान्तराय नव्याम्बुदाभरुचिराय नमः परस्मै। ॐ नमो वासुदेवाय लोकानुग्रहकारिणे धर्मस्य स्थापनार्थाय यथेच्छवपुषे नमः। सृष्टिस्थित्यनुसंहारान् मनसा कुर्वते नमः। संहृत्य सकलान् लोकान् शायिने वटपल्लवे सदानन्दाय शान्ताय चित्स्वरूपाय विष्णवे स्वेच्छाधीनचरित्राय निरीशायेश्वराय च मुक्तिप्रदायिने सद्यो मुमुक्षूणां महात्मनां वसते भक्तचित्तेषु हृदये योगिनामपि। चराचरमिदं कृत्स्नं तेजसा व्याप्य तिष्ठते। विश्वाधिकाय महतो महतेडोरणीयसे स्तूयमानाय दान्ताय वाक्यैरुपनिषद्भवैः अपारघोरसंसार सागरोत्तारहेतवे नमस्ते लोकनाथाय लोकातीताय ते नमः। नमः परमकल्याण निधये परमात्मने अच्युताय प्रमेयाय निर्गुणाय नमो नमः। नमः सहस्रशिरसे नमः सततभास्वते नमः कमलनेत्राय नमोऽनन्ताय विष्णवे नमस्त्रिमूर्तये धात्रे नमस्त्रियुगशक्तये नमः समस्तसुहृदे नमः सततजिष्णवे शङ्खचक्रगदापद्म धारिणे लोकधारिणे स्फुरत्किरीटकेयूर मुकुटाङ्गदधारिणे निर्द्वन्द्वाय निरीहाय निर्विकाराय वै नमः। पाहि मां पुण्डरीकाक्ष शरण्यशरणागतं त्वमेव सर्वभूतानामाश्रयः परमागतिः। त्वयि स्थितं यथा चित्तं न मे चञ्चलतां व्रजेत्। तथा प्रसीद देवेश शरण्यं त्वागतोऽस्म्यहं। नमस्तुभ्यं नमस्तुभ्यं। भूयो भूयो नमो नमः। नारायणाय नलिनायतलोचनाय नाथाय पत्ररथनायकवाहनाय नालीकसद्मरमणीयभुजान्तराय नव्याम्बुदाभरुचिराय नमः परस्मै। ॐ नमो वासुदेवाय लोकानुग्रहकारिणे धर्मस्य स्थापनार्थाय यथेच्छवपुषे नमः। सृष्टिस्थित्यनुसंहारान् मनसा कुर्वते नमः। संहृत्य सकलान् लोकान् शायिने वटपल्लवे सदानन्दाय शान्ताय चित्स्वरूपाय विष्णवे स्वेच्छाधीनचरित्राय निरीशायेश्वराय च मुक्तिप्रदायिने सद्यो मुमुक्षूणां महात्मनां वसते भक्तचित्तेषु हृदये योगिनामपि। चराचरमिदं कृत्स्नं तेजसा व्याप्य तिष्ठते विश्वाधिकाय महतो महतेडोरणीयसे। स्तूयमानाय दान्ताय वाक्यैरुपनिषद्भवैः अपारघोरसंसार सागरोत्तारहेतवे नमस्ते लोकनाथाय लोकातीताय ते नमः। नमः परमकल्याण निधये परमात्मने अच्युताय प्रमेयाय निर्गुणाय नमो नमः। नमः सहस्रशिरसे नमः सततभास्वते नमः कमलनेत्राय नमोऽनन्ताय विष्णवे। नमस्त्रिमूर्तये धात्रे नमस्त्रियुगशक्तये नमः समस्तसुहृदे नमः सततजिष्णवे। शङ्खचक्रगदापद्म धारिणे लोकधारिणे स्फुरत्किरीटकेयूर मुकुटाङ्गदधारिणे निर्द्वन्द्वाय निरीहाय निर्विकाराय वै नमः। पाहि मां पुण्डरीकाक्ष शरण्यशरणागतं त्वमेव सर्वभूतानामाश्रयः परमागतिः। त्वयि स्थितं यथा चित्तं न मे चञ्चलतां व्रजेत् तथा प्रसीद देवेश शरण्यं त्वागतोऽस्म्यहम्। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमो नमः। नारायणाय नलिनायतलोचनाय नाथाय पत्ररथनायकवाहनाय नालीकसद्मरमणीयभुजान्तराय नव्याम्बुदाभरुचिराय नमः परस्मै। ॐ नमो वासुदेवाय लोकानुग्रहकारिणे धर्मस्य स्थापनार्थाय यथेच्छवपुषे नमः। सृष्टिस्थित्यनुसंहारान् मनसा कुर्वते नमः। संहृत्य सकलान् लोकान् शायिने वटपल्लवे सदानन्दाय शान्ताय चित्स्वरूपाय विष्णवे स्वेच्छाधीनचरित्राय निरीशायेश्वराय च मुक्तिप्रदायिने सद्यो मुमुक्षूणां महात्मनां वसते भक्तचित्तेषु हृदये योगिनामपि। चराचरमिदं कृत्स्नं तेजसा व्याप्य तिष्ठते विश्वाधिकाय महतो महतेडोरणीयसे। स्तूयमानाय दान्ताय वाक्यैरुपनिषद्भवैः अपारघोरसंसार सागरोत्तारहेतवे नमस्ते लोकनाथाय लोकातीताय ते नमः। नमः परमकल्याण निधये परमात्मने अच्युताय प्रमेयाय निर्गुणाय नमो नमः। नमः सहस्रशिरसे नमः सततभास्वते नमः कमलनेत्राय नमोऽनन्ताय विष्णवे। नमस्त्रिमूर्तये धात्रे नमस्त्रियुगशक्तये नमः समस्तसुहृदे नमः सततजिष्णवे। शङ्खचक्रगदापद्म धारिणे लोकधारिणे स्फुरत्किरीटकेयूर मुकुटाङ्गदधारिणे निर्द्वन्द्वाय निरीहाय निर्विकाराय वै नमः। पाहि मां पुण्डरीकाक्ष शरण्यशरणागतं त्वमेव सर्वभूतानामाश्रयः परमागतिः। त्वयि स्थितं यथा चित्तं न मे चञ्चलतां व्रजेत् तथा प्रसीद देवेश शरण्यं त्वागतोऽस्म्यहं। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमो नमः। नारायणाय नलिनायतलोचनाय नाथाय पत्ररथनायकवाहनाय नालीकसद्मरमणीयभुजान्तराय नव्याम्बुदाभरुचिराय नमः परस्मै। ॐ नमो वासुदेवाय लोकानुग्रहकारिणे धर्मस्य स्थापनार्थाय यथेच्छवपुषे नमः। सृष्टिस्थित्यनुसंहारान् मनसा कुर्वते नमः। संहृत्य सकलान् लोकान् शायिने वटपल्लवे सदानन्दाय शान्ताय चित्स्वरूपाय विष्णवे स्वेच्छाधीनचरित्राय निरीशायेश्वराय च मुक्तिप्रदायिने सद्यो मुमुक्षूणां महात्मनां वसते भक्तचित्तेषु हृदये योगिनामपि। चराचरमिदं कृत्स्नं तेजसा व्याप्य तिष्ठते विश्वाधिकाय महतो महतेडोरणीयसे। स्तूयमानाय दान्ताय वाक्यैरुपनिषद्भवैः अपारघोरसंसार सागरोत्तारहेतवे नमस्ते लोकनाथाय लोकातीताय ते नमः। नमः परमकल्याण निधये परमात्मने अच्युताय प्रमेयाय निर्गुणाय नमो नमः। नमः सहस्रशिरसे नमः सततभास्वते नमः कमलनेत्राय नमोऽनन्ताय विष्णवे। नमस्त्रिमूर्तये धात्रे नमस्त्रियुगशक्तये नमः समस्तसुहृदे नमः सततजिष्णवे। शङ्खचक्रगदापद्म धारिणे लोकधारिणे स्फुरत्किरीटकेयूर मुकुटाङ्गदधारिणे निर्द्वन्द्वाय निरीहाय निर्विकाराय वै नमः। पाहि मां पुण्डरीकाक्ष शरण्यशरणागतं त्वमेव सर्वभूतानामाश्रयः परमागतिः। त्वयि स्थितं यथा चित्तं न मे चञ्चलतां व्रजेत् तथा प्रसीद देवेश शरण्यं त्वागतोऽस्म्यहं। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमो नमः। इति श्रीपद्मपुराणे उत्तरखण्डे मृगशृङ्गकृतं श्रीनारायणस्तोत्रं सम्पूर्णम्।